गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रीगुरुचरणकमलेभ्यो नमो नमः। इदानीं शब्दरत्नग्रन्थः आरभ्यते। तत्र प्रथमा पङ्क्तिः उच्यताम्। व्यर्थं स्यादिति न च अस्यापत्यम् इह इत्यादौ प्रत्ययवत् प्रत्ययत्व प्रयुक्तनिषेध बाधेन तच्चरितार्थम् अ अस् इ इत्यवस्थायां प्रवृत्तिसंज्ञाया एकदेश विकृत न्यायेन सुलभत्वात् इदानीं मनोरमा ग्रन्थे व्यर्थं स्यात् तद्धितान्तस्य संज्ञा विधानं व्यर्थं स्यात् इति मूलग्रन्थः अस्ति। यदि प्रत्ययान्तो न पर्युदस्येत, यदि प्रत्ययान्त पर्युदासः न स्यात् पूर्वस्मिन् सूत्रे, तर्हि औपगव इत्यादीनां तद्धितान्तानां पूर्वसूत्रेणैव प्रातिपदिकत्वं सिद्धं, तथा च उत्तरसूत्रे तद्धितान्तस्य संज्ञा विधानार्थं तद्धितग्रहणं व्यर्थं स्यात् इति मूलग्रन्थः आसीत्। तत्र तदुपरि शब्दरत्नकारैः शङ्का क्रियते। इत्युक्ते तद्धितान्तस्य संज्ञा विधानं चरितार्थमेव आवश्यकमेव। उत्तरसूत्रे तद्धितान्तस्य संज्ञा विधानार्थं तद्धितग्रहणम् आवश्यकमेव, न तु व्यर्थम्। व्यर्थे सति प्रत्ययान्त पर्युदासे मानं भवितुमर्हति तद्धितग्रहणं, किन्तु तस्य वैयर्थ्यं नास्ति, तस्य एकत्र चारितार्थ्यं प्रदर्श्यते। तत्स्थलम् अस्ति अस्यापत्यम् इह। अस्य अ इत्युक्ते अकारो वासुदेवः, तस्य अपत्यम् इत्यस्मिन् अर्थे अत इय इति सूत्रेण अदन्त प्रकृतिक षष्ठ्यन्त समर्थ सुबन्तात् अपत्यम् इत्यस्मिन् अर्थे इय प्रत्ययः विधीयते। तर्हि अ अस् इय इय इत्यत्र यकारस्य इक् संज्ञा लोपः। तर्हि अ अस् इ इत्यवस्थायाम्, अस्याम् अवस्थायां किं भवति? प्रातिपदिक संज्ञा भवति। अस्य केन? तद्धितग्रहणेन भवति। नाम कार्यकालपक्षे इदानीम् अस्याम् अवस्थायाम् अस्य प्रातिपदिक संज्ञा तद्धितग्रहणेन भवति, भवति न वा? इदानीं पूर्वसूत्रे प्रत्ययस्यैव पर्युदासः अस्ति, प्रत्ययान्तस्य पर्युदासः नास्ति। तर्हि प्रत्ययान्त पर्युदासः नास्ति, अत्र धातु भिन्नत्वं प्रत्यय भिन्नत्वम् एतत् वर्तते। तस्य पूर्वसूत्रेणैव प्रातिपदिक संज्ञा भविष्यति अ अस् इ इत्यस्य। अनन्तरं प्रातिपदिकावयवस्य सुपः अस् इत्यस्य लुक् भविष्यति। इदानीम् अकारस्य यस्येति च इत्यनेन लोपः ज्ञायते भवद्भिः सर्वैः। यस्येति च इति सूत्रेण लोपः भवति। तर्हि किम् अवशिष्यते? इ इति एव। इदानीम् अस्य इकारस्य प्रातिपदिक संज्ञा पुनः कर्तव्या अस्ति विभक्त्युत्पत्त्यर्थं। तर्हि यदा कार्यं तदा संज्ञा इति कार्यकालपक्षे इदानीम् इकारस्य प्रातिपदिक संज्ञा विधानार्थं तद्धितग्रहणम् आवश्यकम् अस्ति। यतोहि केवलस्य इकारस्य पूर्वसूत्रेण इदानीं प्रातिपदिक संज्ञा भवितुं नार्हति। कुतः? प्रत्ययभिन्नत्वं नास्ति। प्रत्ययत्व प्रयुक्त निषेधः भविष्यति। अतः पूर्वसूत्रेण अस्य प्रातिपदिक संज्ञा न संभवति। तदर्थम् अस्य इ इत्यस्य प्रातिपदिक संज्ञा विधानार्थं तद्धितान्तस्य संज्ञा अवश्यम् उत्तरसूत्रे तद्धितग्रहणेन
वक्तव्या। तथा च अत्र किमस्ति, इकारे केवले इकारे व्यपदेशिवत् भावेन तद्धितान्त तदादित्वम् आनीय उत्तरसूत्रे कृतद्धितसमासाश्च इति सूत्रे यत् तद्धितग्रहणं वर्तते तेन तद्धितग्रहणेन अस्य इ मात्रस्य प्रातिपदिकसंज्ञा भविष्यति, तदनन्तरं सुबुत्पत्तिः भविष्यति। तथा च तद्धितग्रहणम् आवश्यकमेव, न तु व्यर्थम्। एवञ्च तद्धितग्रहणस्य वैयर्थ्याभावेन पूर्वसूत्रे प्रत्ययान्त पर्युदासे तद्धितग्रहणं प्रमाणं भवितुं नार्हति इति शङ्का। अवगता शङ्का? अ अस् इ इत्यवस्थायाम् अर्थवद् इति सूत्रेण अस्य प्रातिपदिकसंज्ञा, पूर्वसूत्रे इदानीं प्रत्ययान्त पर्युदासो नास्ति, तर्हि अर्थवद् इति सूत्रेण अ अस् इ इत्यस्य प्रातिपदिकसंज्ञा भविष्यति। तदनन्तरं प्रातिपदिकावयवस्य सुपः लुक् भविष्यति, अस् इत्यस्य लुक् भविष्यति, तर्हि अ इ इति स्थितिः। एतदनन्तरं यस्येति च इत्यनेन अकारस्य लोपो भविष्यति, तर्हि इ इकारमात्रम् अवशिष्यते। इदानीम् अस्य इकारस्य पुनः प्रातिपदिकसंज्ञा सुबुत्पत्तये कर्तव्या, तच्च इदानीम् अर्थवद् इति सूत्रेण भवितुं नार्हति, प्रत्ययभिन्नत्वाभावात् इकारस्य। अतः अस्य इकारस्य, केवलस्य इकारस्य प्रातिपदिकसंज्ञा विधानार्थम् उत्तरसूत्रे तद्धितग्रहणम् आवश्यकम्। तथा च उत्तरसूत्रे तद्धितग्रहणं वर्तते, तर्हि तद्धितग्रहणेन तद्धितान्त तदादेः प्रातिपदिकसंज्ञा क्रियते। इदानीम् अयम् इकारः व्यपदेशिवत् भावेन तद्धितान्त तदादि इति मत्वा व्यपदेशिवत् भावेन इकारमात्रे तद्धितान्त तदादित्वम् अस्ति, अतः तस्य तद्धित उत्तरसूत्रेण इदानीं प्रातिपदिकसंज्ञा भविष्यति, तथा च सुबुत्पत्तिः भविष्यति, इहि इति इष्टस्य रूपस्य सिद्धिः भवति। तथा च इकारस्य प्रातिपदिकसंज्ञा विधानार्थं तद्धितग्रहणम् आवश्यकम्। अतः इदं तद्धितग्रहणं प्रत्ययान्त पर्युदासे मानं भवितुं नार्हति। अवगतम्? तर्हि किमुच्यते? समाधानं। समाधानं किमुच्यते? यथोद्देशपक्षे अ अस् इ इत्यस्य यदा पूर्वसूत्रेण प्रातिपदिकसंज्ञा विहिता अस्ति, तत्र अ अस् इ इत्यत्र समुदाये विद्यमानं यत् प्रातिपदिकत्वं, तस्य प्रातिपदिकत्वस्य अत्र लिखितमस्ति एकदेशविकृतन्यायेन, किन्तु तस्य अभिप्रायः अस्ति आनुमानिकस्थान्यादेशभावेन। आनुमानिकस्थान्यादेशभावः ज्ञायते। तत्र अस्मिन् शास्त्रे, व्याकरणशास्त्रे द्विविधः स्थान्यादेशभावः वर्तते। एकस्तु श्रौतस्थान्यादेशभावः। श्रौतस्थान्यादेशभावः एकः भवति। जरायाः जरस्, अन्यतरस्याम् इत्यादिषु तत्र श्रौतः स्थान्यादेशभावः वर्तते। एवं आनुमानिकस्थान्यादेशभावोऽपि एकः अस्ति। आनुमानिकस्थान्यादेशभावः किमर्थं स्वीक्रियते? तर्हि शब्दानित्यत्ववारणार्थम्। शब्दस्य सिद्धान्ते नित्यत्वं स्वीक्रियते। तर्हि नित्येषु शब्देषु अविकारिषु, तत्र कूटस्थेषु अविचालिषु नित्येषु शब्देषु विकारः न संभवति। कथं नित्यै शब्दैः कथं भाव्यम्? अविकारिभिः भाव्यम्। तत्र भाष्यकारैः उक्तं किं? कूटस्थैः अविचालिभिः अनपायोपजन विकारैः इति उक्तम्। वर्णैः भवितव्यं। कथं भवितव्यं? कूटस्थैः। कूट इव तिष्ठति इति कूटस्थः। यथा कूटः कूटवत् तिष्ठति। शब्दः तत्र कूटः ज्ञायते, यस्मिन्
किञ्चित् लौहादिकं संस्थाप्य तस्य परिष्कारादिकं क्रियते लोहस्य। तत्र अधः यत् इष्टिका भवति तत् कूटः इति उच्यते। तत्र किं भवति, कोऽपि यथा ओखली ज्ञायते भवद्भिः, ओखली, तत्र ओखली इति भवति खलु, तत्र किमपि स्थाप्य अस्माभिः चूर्णादिकं तस्य निर्मीयते। तत्र यस्मिन् स्थाप्यते तत्र विकारः कोऽपि न जायते, सः कूटः इति। कूटवत् तिष्ठति इत्युक्ते तत्र कोऽपि विकारः न भवति। तर्हि शब्दाः अपि नित्याः। नित्येषु शब्देषु तत्र कथं नित्यैः शब्दैः भवितव्यं, कूटस्थैः भवितव्यं, तत्र विकारः कोऽपि न सम्भवति। एवञ्च यदि विकारः भवति चेत् तस्य शब्दस्य अनित्यत्वप्रसङ्गः। यदि अ अस् इ इति वर्तते, अस्य अत्र यदि अस्य प्रातिपदिकसंज्ञा भवति, पुनः नस् अस् इत्यस्य लोपः भवति, पुनः अकारस्य लोपः भवति, एतत् सर्वं यदि उच्यते तर्हि अस्य अनित्यत्वप्रसङ्गः, शब्दस्य अनित्यत्वप्रसङ्गः स्यात्। तस्मात् शब्दानित्यत्ववारणार्थम् अस्माभिः किं क्रियते, अर्थापत्ति मूलक वाक्यांतरकल्पना क्रियते। तत्र किं भवति, वस्तुतः शब्दस्य स्थाने कश्चित् शब्दः आदेशः न भवति। शब्दस्य अपायः अथवा उपजनः, वृद्धिः, अपायः इत्यादिकं शब्दस्य न भवति। अस्माकं बुद्धेरेव परिवर्तनं केवलं भवति। यथा इको यणचि इति सूत्रमस्ति। इको यणचि इति सूत्रेण किं क्रियते, अजव्यवहितपूर्वत्वविशिष्टस्य इकः स्थाने यण आदेशः क्रियते इति उच्यते अस्माभिः। किन्तु एवम् उच्यते चेत् सुधी उपास्य इत्यत्र ईकारः पूर्वमस्ति, तस्य ईकारस्य स्थाने यकारः भवति। यकारः भवति तर्हि ईकारः गतः, तर्हि किं जातम्, अपायः जातः। अपायः जातः, इकारस्य अपायः जातः। पुनः यकारस्य आगमः, यकारः तत्र नूतनः आगतः, एवं भवति। एवं चेत् तर्हि शब्दानाम् अनित्यत्वप्रसङ्गः भवति। यतोहि नित्येषु कोऽपि विकारः भवितुं नार्हति। अपायः, उपजनः, एतत् सर्वं नित्येषु भवितुं नार्हति। तर्हि कथं शुद्ध्युपास्या इति, तर्हि इको यणचि इति सूत्रस्य कीदृशः अर्थः वक्तव्यः शब्दनित्यत्वपक्षे। तर्हि अजव्यवहित पूर्वत्वविशिष्ट इक्कर्मकोच्चारणप्रसङ्गे यणकर्मकम् उच्चारणं साधु इति वक्तव्यम्। नाम अजव्यवहित पूर्वत्वविशिष्ट इक् वर्तते खलु, तत्कर्मको उच्चारणप्रसङ्गे यणकर्मकम् उच्चारणं साधु। इदानीं शुद्ध्युपास्यः इत्यत्र किं भवति, पूर्वम् इकारः वर्तते खलु, इक् बुद्धिप्रसङ्गे यण घटित बुद्धिः कर्तव्या, यण घटित बुद्धिः कर्तव्या। इदानीम् अस्माकं बुद्धेः परिवर्तनं केवलं भवति, तत्र वर्णेषु किमपि न भवति। पूर्वं कीदृशी बुद्धिः आसीत्, अजव्यवहित पूर्वत्वविशिष्ट इक् बुद्धिः आसीत्, सुधी उपास्य इति। इदानीम् अनेन शास्त्रेण किं क्रियते, अजव्यवहित पूर्वत्वविशिष्ट यण बुद्धिः कर्तव्या। इकः स्थाने यण बुद्धिः, इक् बुद्धि प्रसंगे यण बुद्धिः कर्तव्या इति उच्यते। तर्हि इदानीं बुद्धेः परिवर्तनम् अस्माभिः कर्तव्यं। बुद्धेस्तु अनित्यत्वमस्ति, बुद्धेः अनित्यत्वमस्ति, एवञ्च शब्दानां नित्यत्वरक्षा भवति। तद्वत् अत्रापि किं भवति, अ अस् इ इत्यस्य स्थाने इ इति बुद्धिः कर्तव्या इति शास्त्रेण बोध्यते। अ अस् इ इत्यस्य स्थाने इ इत्येव बुद्धिः कर्तव्या। नाम तत्र सुपोधातुप्रातिपदिकयो इति शास्त्रमस्ति। तेन अ अस् इ इति बुद्धिप्रसङ्गे अ इ इति बुद्धिः कर्तव्या, अ इ इति बुद्धिप्रसङ्गे इ इति बुद्धिः कर्तव्या इति यस्येति च इत्यस्य तात्पर्यं तावत्पर्यन्तं
अस्माभिः वक्तव्यम्। शब्द शब्द शब्दानित्यत्ववारणार्थम् एवञ्च अस्यां स्थितौ अयम् इदानीं बुद्धेः परिवर्तनं जातं खलु। अयमेव आनुमानिकस्थान्यादेशभावः। आनुमानिकस्थान्यादेशभावः अयमेव। तर्हि अत्र स्थानी यः वर्तते अ अस् इ तत्र विद्यमानः यः धर्मः प्रातिपदिकत्वरूपः धर्मः तस्य धर्मस्य आदेशे इकारे अतिदेशः आनुमानिकस्थान्यादेशभावेन अतिदेशः भविष्यति। तथा च इकारः अपि इदानीं प्रातिपदिकसंज्ञकः सञ्जातः। तत् अवगतं वा? आनुमानिकस्थान्यादेशभावेन अ अस् इ वृत्ति प्रातिपदिकत्वस्य इकारमात्रे अतिदेशः भवति। तथा च इकारे प्रातिपदिकत्वम् इदानीं तद्धितग्रहणं विनापि इकारस्य प्रातिपदिकसंज्ञा सिद्ध्यर्थम् इदानीं तद्धितग्रहणं न अपेक्षितम्। आनुमानिकस्थान्यादेशभावेनैव प्रातिपदिकत्वमत्र आगच्छति। एवञ्च इकारस्य प्रातिपदिकत्वात् स्वाद्युत्पत्तिः भविष्यति इः इति इष्टस्य रूपस्य यथोद्देशपक्षे। अ अस् इ इत्यत्र जाता या इत्यस्य या प्रातिपदिकसंज्ञा जाता अर्थवदिति सूत्रेण सा एव तदेव प्रातिपदिकत्वम् इकारमात्रे आनुमानिकस्थान्यादेशभावेन अतिदिश्यते। अत्र यद्यपि एकदेशविकृतम् अनन्यवद् इति न्यायेन इति लिखितमस्ति किन्तु एकदेशविकृतन्यायस्य अत्र प्रवृत्तिः न भवति। एकदेशविकृतम् अनन्यवद् इति न्यायस्य कुत्र प्रवृत्तिः भवति इति चेत् यत्र जात्यभिव्यञ्जक भूयो दर्शनं यत्र भूयो अवयव दर्शनं यत्र भवति तत्रैव एकदेशविकृतम् अनन्यवद् इति न्यायस्य प्रवृत्तिः स्वीक्रियते। यथा छिन्नेपि पुच्छे श्वा श्वेव श्वैव नाश्वः न गर्धवः इति उच्यते। शुनः पुच्छं छिन्नं भवति चेदपि श्वा किं भवति? श्वा एव भवति। अश्वः न भवति, गर्धवः न भवति। अस्य कः अभिप्रायः? तस्य एकदेशस्य विकारः जातश्चेदपि सः अन्यवत् न भवति। अन्यवत् न भवति, तदेव भवति। अन्यसदृशः सः न भवति। जात्यभिव्यञ्जक भूयो वयव दर्शन सत्वे एकदेशविकृतम् अनन्यवद् इति न्यायस्य प्रवृत्तिः भवति। जात्यभिव्यञ्जक भूयो अवयव दर्शन इदानीं पुच्छं छिन्नं चेदपि अन्ये अवयवाः वर्तन्ते। शुनः मुखम् अस्ति, अन्येपि अवयवाः सन्ति। तेन अस्माकं श्वत्वजातेः अभिव्यक्तिः भवति। तान् अवयवान् दृष्ट्वा श्वत्वजातेः अभिव्यक्तिः प्रतीतिः भवति। सा एव भवति। तर्हि सः अन्यः न भवति। तद्वत् प्रकृते वक्तुं न शक्यते। प्रकृते किं जातम्? इदानीं भूयो अवयव दर्शनम् इत्यस्य कः अभिप्रायः? तत्र किमुच्यते? अर्धविकारे अर्धाधिकविकारे वा एकदेशविकृतम् अनन्यवद् इति न्यायस्य प्रवृत्तिः न भवति इति उच्यते। अर्धविकारे अर्धाधिकविकारे च यत्र अर्धविकारः भवति अर्धाधिकविकारो वा भवति तत्र एकदेशविकृतन्यायस्य प्रवृत्तिः न भवति। प्रकृते किमस्ति? अर्धाधिकविकारः अस्ति। अ अस् इ इत्यस्य बुद्धिप्रसङ्गे इ इति बुद्धिः कृता। तर्हि इदानीं किं जातम्? अर्धाधिकविकारः जातः। अर्धाधिकविकारः जातः खलु। अ अस् इ इत्यस्य
स्थान इदानीं केवलम् इकारमात्रम् अवशिष्टमस्ति। पूर्वम् अ अस् इ इति आसीत्, तस्य प्रातिपदिकत्वम् आसीत्। अनन्तरं नसः लुकि कृते अकारस्य लोपे कृते इकारमात्रम् अवशिष्टं। तर्हि इदानीम् अर्धाधिकविकारः जातः। तर्हि अर्धाधिकविकारः जातः इति कृत्वा अत्र एकदेशविकृतमनन्यवत् इति न्यायेन अत्र प्रातिपदिकत्वं वक्तुं न शक्यते। अर्धाधिकविकारः जातः इति। तर्हि अत्र लिखितमस्ति एकदेशविकृतमनन्यवत्। कैश्चिदेवमपि उच्यते, तत्र अ अस् इ इत्यस्य स्थाने पूर्वम् अ इ इति बुद्धिः भवति। अ इ इति बुद्धिः भवति। तत्र स्थानिवद्भावेन आनुमानिकस्थान्यादेशभावेन तत्र प्रातिपदिकत्वं वर्तते। अ अस् इ इत्यस्य स्थाने अ इ इति यदा बुद्धिः वर्तते तदानीं तत्र आनुमानिकस्थान्यादेशभावेन प्रातिपदिकत्वं वर्तते। पुनः अ इ इत्यस्य स्थाने इ इति वर्तते। तत्र किमस्ति, तत्र अकारस्य लोपः जातः अस्ति। यद्यपि अर्धविकारः अस्ति तथापि तत्र एकदेशविकृतन्यायेन इ इत्यत्र प्रातिपदिकत्वं भवितुम् अर्हति इत्यभिप्रायेण एकदेशविकृतन्यायेन इति शब्दरत्नकारैः लिखितम्। यद्यपि अर्धविकारः अस्ति किन्तु अर्धविकारे सर्वत्र एकदेशविकृतन्यायस्य प्रवृत्तिः न भवति इति न। अर्धविकारे अपि एकदेशविकृतन्यायस्य प्रवृत्तिः भवति, अर्धाधिकविकारेपि भवति। अर्धविकारेपि भवति, अर्धाधिकविकारेपि भवति। कुत्र न भवति? यत्र जात्यभिव्यञ्जक जातिव्यञ्जक भूयो अवयव दर्शनं नास्ति तत्र न भवति। यत्र जातिव्यञ्जक अवयव दर्शनम् अस्ति, इदानीं शु श्वा वर्तते, तस्य पुच्छं छिन्नं, पादाः छिन्नाः, सर्वं छिन्नं, मुखमस्ति चेदपि सः श्वा इत्येव प्रतीतिः भवति। तस्य अश्वः गर्दभः इत्यादि प्रतीतिः न भवति, श्वा इत्येव प्रतीतिः तत्र वर्तते। अर्धाधिकविकारे जाते अपि यदि जातिव्यञ्जक अवयवदर्शनम् अस्ति चेत् तदानीम् एकदेशविकृतन्यायस्य प्रवृत्तिः स्वीक्रियते। एवञ्च एकदेशविकृतन्यायस्य अप्रवृत्तौ जातिव्यञ्जक भूयो अवयवदर्शनाभावः तत्र कारणमस्ति, न तु अर्धविकारः अर्धाधिकविकारः इति। अतः तथापि समन्वयः क्रियते अस्य ग्रन्थस्य। किन्तु संप्रदाये एकदेशविकृतन्यायेन इत्यस्य अभिप्रायः आनुमानिकस्थान्यादेशभावेन इत्येव वर्तते। आनुमानिकस्थान्यादेशभावेन अत्र प्रातिपदिकत्वस्य अतिदेशः क्रियते। जात्यभिव्यञ्जक इति किमस्ति? जाति यथा श्वा वर्तते खलु, श्वा शब्देषु अपि अत्र प्रातिपदिकत्व अभिव्यञ्जक अवयवः यदि अस्ति चेत्, प्रातिपदिकत्वाभिव्यञ्जक अवयवः अस्ति चेत्, नाम यः धर्मः अतिदेष्टव्यः अस्ति तद्धर्मस्य तस्य धर्मस्य अभिव्यञ्जकः कश्चन अवयवः वर्तते चेत्, तद्धर्म अभिव्यञ्जकस्य दर्शनम् अस्ति चेत्, ज्ञानम् अस्ति चेत् भवितुम् अर्हति इत्यभिप्रायः। अयमेव अभिप्रायः। अत्र जात्यभिव्यञ्जक इत्युक्ते जातिपदेन अतिदिदीक्षितः धर्मः ग्राह्यः। यस्य धर्मस्य अतिदेशः अस्माभिः क्रियते सः धर्मः जातिपदेन शब्दविषये ग्राह्यः। तर्हि इदानीं किं जातं? तद्धितग्रहणं व्यर्थमेव। अस्य संज्ञाविधानार्थं तद्धितग्रहणं नापेक्षितम्। आनुमानिकस्थान्यादेशभावेनैव प्रातिपदिकत्वं। यथोद्देशपक्षेण समाधानमस्ति, कार्यकालपक्षेण शङ्का वर्तते। शङ्का कार्यकालपक्षे वर्तते, एवं यथोद्देशपक्षेण समाधानमस्ति। एकार्थी भावेनेति न चैतत् प्रत्ययमात्रस्य
तन्मात्रे एकार्थी भावा भावादिति भावः। किम् अन्ते अर्थव्यर्थं स्यादिति न च अस्यापत्यम् इत्यादौ प्रत्ययत्व प्रयुक्त निषेध बाधनेन तच्चरिता प्रत्ययत्व प्रयुक्त निषेधः प्रसक्तः इ इत्यत्र तद्बाधनार्थं तद्धितग्रहणं चरितार्थं तस्य निषेधस्य अप्रत्ययः इति निषेधस्य बाधनार्थं तद्धितग्रहणम् उत्तरसूत्रे चरितार्थम् इति न अस् अस् इ इत्यवस्थायां जातायाः प्रातिपदिकसंज्ञायाः एकदेशविकृतन्यायेन तत्रापि सुलभत्वात् अवगतम्? अग्रे किमस्ति? एकार्थी भावेनेति एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वं प्रशंसामूलम् इति मूलग्रन्थस्य पङ्क्तिः। न चैतत् प्रत्यय मात्रस्य तन्मात्रे एकार्थी भावा भावाद् इति भावः। एवञ्च अर्थवदित्यनुवृत्ति सामर्थ्यात् तत्र सूत्रे उत्तरसूत्रे तद्धित पदेन कृत् पदेन च तद्धितान्तस्य कृदन्तस्य च ग्रहणं भवति। कुतः? यतोहि अर्थवदिति पदे तत्र प्राशस्त्यार्थे मतुः वर्तते। एवं प्राशस्त्यञ्च एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्व रूपम् अर्थगतं प्राशस्त्यम् अत्र एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्व रूपं ग्राह्यमस्ति इति उक्तम्। तादृशः अर्थः केवलस्य प्रत्ययस्य न संभवति। अतः तत्र तदन्तं ग्राह्यम्। इदम् आसीत् मूलं तदेव उच्यते न चैतत् प्रत्ययमात्रस्य। न चैतत् नाम एतादृशं यत् प्राशस्त्यमस्ति तत् प्रत्ययमात्रस्य वक्तुं न शक्यते। तन्मात्रे एकार्थी भावा भावादिति भावः। तन्मात्रे एकार्थी भावा भावात् प्रत्ययमात्रे एकार्थी भावः न भवितुम् अर्हति। एकार्थी भावः नाम किम्? अनेके अर्थाः यदा एकः अर्थः भवति न एकः अनेकः अनेकः एकः संपद्यते इति एकार्थी भावः। अनेकेषाम् अर्थानां यदा एकार्थत्वं संपद्यते अनेकेषां स्वतन्त्राणाम् अर्थानां स्वातन्त्र्येण उपस्थितानाम् अर्थानां यदा एकोपस्थिति विषयत्वं भवति एकोपस्थितौ एव यदा ते अर्थाः विषयाः भवन्ति तदानीं तत्र एकार्थी भावः इति उच्यते। एकार्थी भावो नाम तत्र शक्ति विशेषः अस्ति। अस्माभिः वैयाकरणैः वृत्तिषु नाम कृदन्त तद्धितान्त समास सनाद्यन्त एकशेष इत्यादिषु एतासु वृत्तिषु काचित् शक्तिः स्वीक्रियते। सा शक्तिः एकार्थी भाव शब्देन व्यवह्रियते। तत्र किम् एकार्थी भावस्य किं लक्षणमस्ति? पृथक् पृथक् अर्थोपस्थापकानां पदानां समुदाय शक्त्या एकोपस्थितिजनकत्वम्। राज्ञः पुरुषः इदानीं राज्ञः इति पृथक् पदमस्ति पुरुषः इति पृथक् पदमस्ति। राज्ञः इति पदेन राजत्वावच्छिन्नस्य राजत्वविशिष्टस्य उपस्थितिः भवति। पुरुषः इति पदेन पुरुषत्वविशिष्टस्य उपस्थितिः भवति। राजपुरुषः इति पदेन कस्य उपस्थितिः भवति? नाम स्वातन्त्र्येण द्वयोः अर्थयोः उपस्थितिः न भवति। पृथक् पृथक् उपस्थितिः न भवति। वाक्ये तु राज्ञः इति पदेन राजत्वावच्छिन्नस्य पृथक् उपस्थितिः, पुरुषः इति पदेन पुरुषत्वावच्छिन्नस्य पृथक् उपस्थितिः। पृथक् पृथक् अर्थोपस्थापकानां पदानां यदा समुदायशक्त्या नाम राजपुरुषः इति समुदायशक्त्या
एको विशिष्टैकोपस्थितिजनकत्वं तत्र समुदायशक्त्या राजविशिष्टपुरुषः इति एका एव उपस्थितिः राजपुरुषः इति समुदायेन भवति तत्र पृथक् पृथक् उपस्थितिः न भवति तर्हि तादृशी या एका विशिष्टोपस्थितिः तादृश उपस्थिति जनकत्वं राजपुरुषः इति वृत्तौ वर्तते इदमेव विशिष्ट एकोपस्थिति जनकत्वमेव एकार्थी भावरूपं सामर्थ्यम् इति उच्यते तर्हि राजपुरुषः इत्यादिषु वृत्तिषु एव तत्र एकार्थी भावरूपं सामर्थ्यं स्वीक्रियते इत्युक्ते यत्र अर्थवद्वितीयः संभवति यत्र अर्थवद्वितीयः अस्ति अर्थवद्वितीयो नाम इदानीं राजपुरुष इत्यत्र राज इति एकं पदमस्ति एवं पुरुषः इति पदं वर्तते तत्र राजपदस्य कश्चन अर्थः वर्तते यद्यपि सः अर्थः स्वातन्त्र्येण राजपुरुषः इति पदात् न उपस्थितो भवति राजपुरुषः इति समुदायात् तु विशिष्टस्यैव अर्थस्य उपस्थितिः एका उपस्थितिः भवति किन्तु तत्र राजपदं वर्तते तस्य स्वातन्त्र्येण अर्थोपस्थापकत्वं वर्तते अर्थवान् वर्तते सः पुरुषः इति अन्य तस्यापि स्वातन्त्र्येण अर्थोपस्थापकत्वम् अन्यत्र वर्तते तर्हि अर्थवन्तौ द्वौ न्यूनातिन्यूनौ अपेक्षितौ सर्वत्र तत्रैव समुदाये यदा तादृशानाम् अर्थवतां समुदायः भवति तत्र एकार्थी भावरूपा शक्तिः अस्माभिः अंगीक्रियते प्रत्ययमात्रस्य तु तथा भवितुं नार्हति केवलस्य प्रत्ययस्य तत्र अर्थवद्वितीयः नास्ति कोऽपि अतः केवलस्य प्रत्ययस्य एकार्थी भावरूपं सामर्थ्यं केवले प्रत्यये न सम्भवति तदेव उच्यते न चैतत् प्रत्ययमात्रस्य तन्मात्रे प्रत्ययमात्रे एकार्थी भावा इति भावः मूलकारस्य मूलग्रन्थस्य वर्तते अतः तत्र तद्धितान्तस्यैव संज्ञा उत्तरसूत्रेण विधातव्या केवलस्य तद्धितस्य संज्ञा वक्तुं न शक्यते यथात् पञ्चसु वृत्तिषु एव भविष्यति एवं भवत्येव एकार्थी भावस्य यस्य प्रातिपदिक संज्ञा चिकीर्षिता तन्मात्र वृत्तिरेव ग्राह्यः तेन पंचनाव प्रिय इति समास घटक पंचनावेतित्यस्य तदितान्तत्व समासत्वयोरपि न प्रातिपदिकत्वम् इदानीं किम् उच्यते प्राशस्त्यार्थकमतु प्रत्ययः वर्तते खलु तद्बलात् कश्चन विशेषः अत्र लभ्यते कीदृशः विशेषः लभ्यते इति चेत् एकार्थी भावः यस्य प्रातिपदिक संज्ञा चिकीर्षिता तन्मात्र वृत्तिः ग्राह्या तन्मात्रवृत्तिरेव ग्राह्या इति कश्चन विशेषः प्राशस्त्यार्थकमतु प्रत्यय बलात् लभ्यते स विशेषः इदानीं शब्दरत्नकारैः उच्यते तेन अनेन किं प्रयोजनम् इति चेत् पंचनाव प्रिय इत्यत्र पंचनाव इत्यस्य पंचनाव प्रियः घटक पंचनाव इत्यस्य न प्रातिपदिकत्वं तस्य प्रातिपदिक संज्ञा न भवति इति तस्य फलं सतिः प्रातिपदिकत्वे तत्र गीपापत्ति स्यात् गीप् स्यात् अतः प्रातिपदिकत्वं तस्य नेष्टम् इति तु मनसि निधातव्यम् किन्तु प्रातिपदिकत्वं तस्य यदि एवं न उच्यते एकार्थी भावश्च यस्य प्रातिपदिक संज्ञा चिकीर्षिता तन्मात्रवृत्तिरेव ग्राह्या इति यदि नोच्यते चेत् इदानीं पंचनाव प्रिय घटक पंचनाव इत्यस्यापि प्रातिपदिकत्वापत्तिः स्यात् तत् कथम् इति पश्यतु
पंच नावः प्रियः यस्य प्रियाः यस्य पंच नावः प्रियाः यस्य इति नाम तत्र तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण किं भवति अत्र पंच पंचन जस् नौ जस् प्रिय जस् इति वर्तते अत्र उत्तरपदे परतः नाम अत्र उत्तरपदं किमस्ति प्रिय जस् उत्तरपदम् इत्युक्ते समासस्य चरमावयवः अत्र बहुव्रीहि समासः अस्ति सम्पूर्णे बहुव्रीहि समासः पंचन जस् नौ जस् प्रिय जस् अत्र बहुव्रीहि समासः तत्र उत्तरपदं किमस्ति प्रिय जस् तर्हि उत्तरपदे परतः पूर्वस्य संख्यापूर्वः वर्तते पंचन जस् नौ जस् इति तस्य द्विगु संज्ञा भवति तस्य समास संज्ञा अस्ति द्विगु समासत्वं द्विगुत्वं द्विगु द्विगु गर्भित बहुव्रीहि समासः एवं द्विगु घटित तर्हि तस्य द्विगुत्वमस्ति द्विगु समासत्वमस्ति कस्य पंचन जस् नौ जस् इत्यस्य इदानीं तत्र द्विगु संज्ञा अस्ति इति कृत्वा नामो द्विगो इति सूत्रेण तत्र टच भवति टच इति समासान्तः टच प्रत्ययः द्विगु समासस्य नाम पंचन जस् नौ जस् इति यः यत् अलौकिक विग्रहवाक्यं वर्तते तस्य द्विगु संज्ञा वर्तते पंचन जस् नौ जस् प्रिय जस् इति यद् वाक्यं वर्तते तस्य बहुव्रीहि संज्ञा वर्तते इदानीं द्विगु संज्ञा यस्य वर्तते नाम पंचन जस् नौ जस् इत्यस्य तस्य अलौकिक विग्रहवाक्यस्य अन्तः अवयवः टच भवति तर्हि अ आगच्छति तत्र अन्ते पंचन जस् नौ जस् अ इति स्थितिः अनन्तरं किमस्ति प्रिय जस् इति अस्त्येव प्रिय जस् इति अग्रे अस्त्येव तर्हि पंचन जस् नौ जस् अप्रिय जस् इति स्थितिः इदानीं समासस्य किमपि वक्तव्यमस्ति टच नामो द्विगोः इति सूत्रेण तर्हि इदानीं पंचन जस् नौ जस् अ टच इत्यस्य अ इति अवशिष्यते इदानीम् अस्मिन् समुदाये इदानीं टच इति यः वर्तते समासान्तः सः तद्धितसंज्ञकः तद्धितसंज्ञकः अस्ति तर्हि कस्मात् आगतः टच पंचन जस् नौ जस् इत्यस्मात् आगतः टच तर्हि इदानीं पंचन जस् नौ जस् अ इत्यत्र तद्धितान्त तदादित्वमस्ति अस्ति न वा अस्ति एवं तत्र समासत्वमपि अस्ति तदपि अस्ति द्विगुत्वं यतोहि तस्य समास संज्ञा कस्य अस्ति द्विगु समास संज्ञा पंचन जस् नौ जस् इत्यस्य अस्ति तस्य अवयवः एव अयम् अकारः समासान्तः तर्हि तावत्पर्यन्तं द्विगुत्वं समासत्वमपि वर्तते एवं तद्धितान्तत्वमपि वर्तते स्पष्टमस्ति इदानीम् एकार्थी भावः कुत्र वर्तते पश्यतु एकार्थी भावस्तु पंचन जस् नौ जस् अप्रिय जस् अस्मिन् समुदाये पर्याप्तः अस्मिन् समुदाये प्रसृतः तावता अत्र नास्ति इति न सर्वत्र अस्ति तत्र पंचन जस् नौ जस् अप्रिय जस् इति समुदाये एकार्थी भावः पर्याप्तः अस्ति अयम् एक एव एकार्थी भावः द्विगु समास प्रयोजकोऽपि अस्ति तद्धित संज्ञक प्रत्यय प्रयोजकोऽपि अस्ति बहुव्रीहि प्रयोजकोऽपि अस्ति भिन्नः भिन्नः एकार्थी भावः नास्ति भिन्नः भिन्नः एकार्थी भावः नाम पंचन जस् नौ जस् अप्रिय जस् इत्येतत् समुदाये पर्याप्तः यः एकार्थी भावः स एव एकार्थी भावः उत्तरपदे परतः तद्धितार्थोत्तरपदसमाहारे च इति समास विधान सामर्थ्यात् स एव एकार्थी भावः द्विगु संज्ञा प्रयोजकोऽपि अस्ति द्विगु संज्ञा प्रयोजकोऽपि अस्ति भिन्नः भिन्नः एकार्थी भावः नास्ति अत्र तावत् इदानीं पंचन जस् नौ जस्
अस्मिन् समुदाये पृथक् एकार्थी भावः तत्र पृथक् एकार्थी भावः इति एवं नास्ति। अवगतं वा? इदानीं पश्यतु, इदानीं एकार्थी भावः पञ्चञ्जस् नौजस् अ इत्यत्रापि वर्तते खलु। तर्हि एकार्थी भावः अस्ति, तर्हि एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वम् इति उच्यते चेत् केवलम् इदानीम् एकार्थी भाव रूप सामर्थ्यं पञ्चञ्जस् नौजस् अ इत्यत्रापि वर्तते। तत्र समुदाये तद्धितान्त तदादित्वमपि अस्ति, समासत्वमपि अस्ति। तर्हि तस्य इदानीं प्रातिपदिक संज्ञा स्यात्, किन्तु तस्य यदि प्रातिपदिक संज्ञा भवति चेत् तर्हि गीपापत्तिः भविष्यति। तस्य प्रातिपदिक संज्ञा नेष्टा। तर्हि कथं वारणं कर्तव्यं? वारणं क्रियते एवं रीत्या, यस्य प्रातिपदिक संज्ञा चिकीर्षिता, यस्य कर्तुम् इष्टा, तन्मात्र वृत्तिरेव एकार्थी भावः ग्राह्यः। तर्हि इदानीं किमस्ति? इदानीं पञ्चञ्जस् नौजस् अ इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता, तर्हि एकार्थी भावः तन्मात्र वृत्तिरेव भवेत्। तन्मात्र वृत्ति नाम तद्वृत्तित्वे सति तदितर अवृत्तिः, तन्मात्र वृत्तिः एव भवेत्, तस्मिन् एव भवेत् सः एकार्थी भावः, अन्यत्र न भवेत्। किन्तु अत्र का स्थितिः अस्ति? अत्र यः एकार्थी भावः अस्ति सः न तन्मात्र वृत्तिः। पञ्चञ्जस् नौजस् अ इत्यत्र तु वर्तते, किन्तु पञ्चञ्जस् नौजस् अ प्रियजस् इत्यत्रापि वर्तते। अतः तन्मात्र वृत्तिरेकार्थी भावः अत्र नास्ति इति कृत्वा पञ्चञ्जस् नौजस् अ इत्यत्र तद्धितान्तत्व समासत्व एतत् सर्वम् अस्ति चेदपि अस्य प्रातिपदिक संज्ञा न भवति। अवगतम्? इदं कथं लब्धम्? इदं प्राशस्त्यार्थक मतु प्रत्यय बलात्। यतो हि प्रशंसायां मतुमस्ति, प्रशंसायां मतुमस्ति चेत् एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वम् अपेक्षितमस्ति। तर्हि पञ्चञ्जस् नौजस् अप्रियजस् इत्येतत् घटक पञ्चञ्जस् नौजस् अ इति शब्दः समुदायः लौकिके प्रयोगे प्रसिद्धः, स्वातन्त्र्येण प्रसिद्धः नास्ति। एतद् घटकः, किन्तु सर्वस्मिन् एकार्थी भावस्य पर्याप्तिः अस्ति। तस्यैव पञ्चनावप्रियः इत्यस्यैव लौकिके प्रयोगे प्रसिद्धत्वम् अस्ति इति कृत्वा तस्यैव प्रातिपदिक संज्ञा भवति, न तु तद् घटकस्य पञ्चञ्जस् नौजस् अ इत्येतस्य। अवगतम्? अग्रे एकार्थी भावश्च यस्य प्रातिपदिक संज्ञा चिकीर्षिता तन्मात्र वृत्तिरेव ग्राह्यः, तेन पञ्चनावप्रियः इति समास घटक पंचनावेत्यत्र तद्धितान्तत्व समासत्वयोः अपि न प्रातिपदिकत्वम्। प्रिय शब्दान्त एव तत्रैकार्थी भावो न तु तन्मात्र इत्यदोषात्। प्रिय शब्दान्ते एव तत्र एकार्थी भावः न तु तन्मात्रे। तजन्त मात्रे एकार्थी भावः नास्ति। तजन्ते अस्ति एकार्थी भावः, किन्तु तजन्त मात्रे एकार्थी भावः नास्ति। प्रिय शब्दान्ते एव तत्र एकार्थी भावः। न च क्विबन्ते दोषः। न च क्विबन्ते दोषः। कथं दोषः? तत्र धातोः एव विशिष्टार्थबोधकत्वेन अर्थवद्वितीया भावेन पृथगार्थानामेकोपस्थितिजनकत्वरूपैकार्थी भावाभावादिति वाच्यम्। इदानीं पुनः एका आशंका। एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वम् एतादृशं प्राशस्त्यं गृह्यते चेत् क्विबन्तस्य कथं प्रातिपदिक संज्ञा स्यात्? लिह इति वर्तते। लिह इत्यस्मात् धातुः क्विपि कृते तत्र सर्वापहारी लोपः भवति क्विपः, तर्हि लिह इत्येव अवशिष्यते। इदानीं लिह इत्यस्य प्रातिपदिक संज्ञा कर्तव्या खलु। इदानीं
तत्र क्विपः लोपः जातः तर्हि इदानीं किम् अवशिष्टं धातुमात्रम् अवशिष्टमस्ति तर्हि पृथगर्थोपस्थापकं तत्र अन्यत् किमपि नास्ति अयमेव लिह धातुः तत्र क्विपः अर्थमपि वक्ति ब्रवीति नाम क्विपः यः अर्थः कर्तृरूपः अर्थः तस्य अर्थस्य यः शिष्यते सलुप्यमानार्थाभिधायी इति न्यायेन धातुना एव उपस्थितिः भवति लिह इत्यनेनैव उपस्थितिः भवति तर्हि अत्र किमस्ति विशिष्टार्थोपस्थापकत्वम् एकस्य धातोः एव वर्तते एकस्यैव शब्दस्य वर्तते खलु इदानीं धातु लिह धातुरेव लेहनरूपा क्रिया अथ च कर्तृरूपः अर्थः एतद्द्वयमपि लिह धातुना एव उपस्थाप्यते नाम विशिष्टोपस्थितिः लेहनकर्ता इति अर्थः भवति लिह इत्यस्य तर्हि अत्र द्वितीयं किमपि अर्थवत् द्वितीयः कोऽपि नास्ति अर्थवान् द्वितीयः कोऽपि नास्ति अत्र अस्ति वा नास्ति तर्हि इदानीम् एकार्थी भावस्य लक्षणं किं वर्तते पृथक् पृथक् अर्थोपस्थापकानां पदानां समुदायशक्त्या विशिष्ट एकोपस्थितिजनकत्वम् इति उक्तं खलु तर्हि अत्र तु पृथक् पृथक् अर्थोपस्थकानां पदानां समुदायः नास्ति अत्र तु एक एव वर्तते लिह इति तर्हि एकेन लिह इति धातुना एव विशिष्टार्थस्य उपस्थितिः भवति तर्हि तादृशलक्षणम् अत्र नास्ति तर्हि अत्र एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वं न वक्तुं शक्यते इति अवगतं वा तर्हि अस्य प्रातिपदिकसंज्ञा कथं स्यात् अस्य प्रातिपदिकसंज्ञा कथं स्यात् तर्हि तत्र उच्यते उच्यताम् न च क्विबन्ते दोषः अलौकिके अलौकिके वाक्ये कल्पितेकार्थी भावस्य तत्राप्यारोपेण अदोषात् तर्हि किमुच्यते अलौकिके वाक्ये अलौकिकं वाक्यं नाम लिह क्विप् इति अलौकिकं वाक्यं तस्मिन् वाक्ये यः एकार्थी भावः वर्तते कीदृशः एकार्थी भावः कल्पितः एकार्थी भावः तस्मिन् वाक्येऽपि वास्तवः एकार्थी भावः नास्ति वास्तवः एकार्थी भावः वृत्तौ एव वर्तते राजपुरुषः अथवा लोके यस्य प्रयोगः क्रियते अस्माभिः तत्रैव वास्तवः एकार्थी भावः भवति अवगतं वा अलौकिकं यत् विग्रहवाक्यमस्ति लिह क्विप् तत्र किं क्रियते वास्तवस्य एकार्थी भावस्य आरोपः तत्र क्रियते किं क्रियते एकार्थी भावस्य आरोपः क्रियते नाम कल्पितः एकार्थी भावः भवति तत्र कुत्र अलौकिके विग्रहवाक्ये यथा राजन्नस्पुरुषु इति वाक्यमस्ति तस्मिन् विग्रहवाक्ये अलौकिक विग्रहवाक्ये अस्माभिः किं क्रियते राजपुरुषः इत्यत्र विद्यमानः यः एकार्थी भावः तस्य आरोपः क्रियते राजन्नस्पुरुषु इत्यत्र आरोपः क्रियते राजपुरुषः इति पदेनैव खलु विशिष्टोपस्थितिः भवति लोके राजपुरुषम् आनय राजपुरुषः इति उच्चार्यते चेदेव राजविशिष्टस्य पुरुषस्य उपस्थितिः भवति तर्हि एक विशिष्टैकोपस्थितिजनकत्वं कुत्र अस्ति पुरुषः लोके विशिष्टैकोपस्थितिजनकत्वं राजपुरुषः इत्यत्रैव वर्तते तर्हि वास्तवः एकार्थी भावः तत्रैव अस्ति तस्य इदानीम् अस्माभिः किं क्रियते अलौकिक विग्रहवाक्ये राजन्नस्पुरुषु इत्यत्र आरोपः क्रियते आरोपः क्रियते तदेव तमेव आरोपितम् एकार्थी भावरूपं सामर्थ्यमादाय तस्य समाससंज्ञा भवति अनन्तरं समाससंज्ञा अनन्तरं प्रातिपदिकसंज्ञा भवति अनन्तरं विभक्तीनां लुक् भवति तदानीं राजपुरुषः इति निष्पद्यते अनन्तरं पुनः प्रातिपदिकसंज्ञा इत्यादिकं कृत्वा राजपुरुषः इति प्रयोगस्य साधुत्वं शास्त्रेण प्रतिपाद्यते तर्हि तद्वत्
प्रकृते अपि लीह क्विप् इत्यवस्थायाम् अलौकिक विग्रह वाक्ये यः कल्पितः एकार्थी भावः वर्तते तस्य एकार्थी भावस्य आरोपः पुनः कल्पितस्यैव एकार्थी भावस्य पुनः कल्पना पुनः आरोपः क्रियते लीह इत्यत्र। लीह इत्यत्र आरोपः क्रियते वस्तुतः तत्र एकार्थी भावः नास्ति। कुत्र एकार्थी भावः अस्ति? वस्तुतः लौकिके प्रयोगे प्रसिद्धः यः शब्दः अस्ति तत्रैव एकार्थी भावः वर्तते। तस्य एकार्थी भावस्य लीह क्विप् इत्यत्र आरोपः। पुनश्च लीह क्विप् इत्यत्र विद्यमानः यः एकार्थी भावः तस्य लीह इत्यत्र आरोपं कृत्वा तत्र शास्त्रेण तस्य प्रातिपदिक संज्ञा क्रियते। पुनः ततः सुबाद्युत्पत्तिः स्वाद्युत्पत्तिः भवति। अन्ततो गत्वा लिट् लिट् इत्यादि प्रयोगाणां साधुत्वं शास्त्रेण प्रतिपाद्यते। अवगतं वा? तत्र धातोरेव नाम इदानीं क्विप् क्विपः सर्वापहारी लोपः जातः लिह् इत्येव अवशिष्टः। इदानीं लिह् इत्यनेनैव यः शिष्यते स लुप्यमानार्थः विधायि इति न्यायेन लेहनकर्ता इति अर्थः उपस्थाप्यते। तर्हि धातोरेव विशिष्टार्थवत्वेन अर्थवत् द्वितीयः कोऽपि नास्ति, अन्यः कोऽपि अर्थवान् नास्ति। अत्र धातुरेव एकः एव धातुः एव। तर्हि अर्थवत् द्वितीयः नास्ति चेत् पृथक् पृथक् अर्थोपस्थापकानां पदानां समुदायः नास्ति। समुदायः नास्ति। तर्हि पृथक् पृथक् अर्थोपस्थापकानां पदानां समुदायशक्त्या विशिष्टैकोपस्थितिजनकत्वरूपम् एकार्थी जनकत्वरूपः एकार्थी भावः अत्र कथं भवितुमर्हति? यदि एकार्थी भावः एव नास्ति चेत् कथं तत्र प्रातिपदिक संज्ञा कथं भवेत् इति चेत् तत्र समाधानम् उक्तं। लीह क्विप् इत्यत्र कल्पितः यः एकार्थी भावः तस्य एकार्थी भावस्य लीह इत्यत्र आरोपः क्रियते। तथा च तत्र आरोपेण तस्यापि प्रातिपदिक संज्ञा भावात् तत्र नास्ति। व्यर्थं स्यादिति। किं व्यर्थं स्यात्? सातिग्रहणं। यदि प्रत्ययो न पर्युदस्येत तथा सति सात् पदाद्यो इति सूत्रे सातिग्रहणं व्यर्थं स्यात् इति मूलम्। इदानीं तस्य अभिप्रायवर्णनम्। अनेन प्रत्ययपर्युदासे मानमुक्तम्। अनेन ग्रन्थेन सातिग्रहणं व्यर्थं स्यात् इति ग्रन्थेन प्रत्ययपर्युदासे प्रमाणम् उक्तम्। सातेः प्रातिपदिकत्वे हि ततः औत्सर्गिकैकवचने तस्यापि सुबन्धत्वेन पदत्वे पदादित्वादेव निषेधसिद्धेः तद्व्यर्थमिति भावः। इदं स्पष्टमस्ति। सात् यदि प्रत्यय भिन्नत्वं प्रत्ययपर्युदासः न भवति चेत् अग्निसात् घटकसात् इत्यस्य धातु भिन्नत्वात् प्रत्ययान्त तदादि भिन्नत्वात् अर्थवत्वात् च प्रातिपदिकत्वं स्यात्। प्रातिपदिकत्वे ततः सुबुत्पत्तौ सोः उत्पत्ति स्यात्। अनन्तरं तस्य लुक् अपि स्यात्। स्वमोर् नपुंसकात् लुक् अपि स्यात्। अनन्तरं किं स्यात्? तर्हि तस्य प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन पदत्वं पदत्वे पदादित्वादेव तत्र निषेधः सिद्धः। तर्हि सातिग्रहणं व्यर्थं स्यात्। अतः सातिग्रहणसामर्थ्यात् किं कल्प्यते? तत्र सोऽदुर्वात् तत्त्वादि तस्य च समुदाय प्रातिपदिकत्वे। इदानीं सोः दुर्वारत्वात् इति कुत्र अर्थवत् इति किं? धनं वनम् इत्यादौ प्रतिवर्णं या माभूत् सत्याञ्च तस्यां स्युः। संपूर्णं वदतु। स्वादयस्युः। ननु संख्या एकवचनम् उत्सर्गतः करिष्यते इति सिद्धान्तात् हुप्पटादिभ्य इव सोर् दुर्वारत्वात् इति ग्रन्थः।
सोः दुर्वारत्वम् उक्तं नाम स्वादिप्रत्ययानाम् उत्पत्तिः भविष्यति प्रतिवर्णं यदि संज्ञा भविष्यति तर्हि कः दोषः तर्हि सोः उत्पत्ति स्यात् एकवचनम् उत्सर्गतः करिष्यते इति सिद्धान्तात् यद्यपि संज्ञा कर्मादीनां नास्ति तत्र प्रतीतिः तथापि एकवचनम् उत्सर्गतः करिष्यते इति सिद्धान्तात् तत्र सोः उत्पत्ति प्रतिवर्ण प्रत्येकं वर्णेभ्यः सोः उत्पत्तिः भविष्यति यथा हुंपटादिभ्यः सोः उत्पत्तिः भवति तद्वदत्रापि दुर्वारा सोः उत्पत्तिः दुर्वारा इति मूलग्रन्थः अस्ति इदानीं सोः दुर्वारत्वादिति वदतु तस्य च समुदाय प्रातिपदिकत्वेन अव्यवातत्वात् लुप्त समुदाय संज्ञा चान्तरत्वात् अव्ययव्य प्रातिपदिकत्वात् सुपि सति प्रवर्तते। तस्य च समुदाय प्रातिपदिकावयवत्वेन तस्य च इदानीं किमस्ति धनम् इत्यत्र धन इति शब्दः अस्ति तत्र धकारस्य अकारस्य मकारस्य अकारस्य सर्वेषामपि प्रातिपदिकसंज्ञा भविष्यति तर्हि प्रातिपदिकसंज्ञा भविष्यति चेत् प्रत्येकं वर्णेभ्यः स्वादि उत्पत्तिः भविष्यति अनन्तरं समुदायस्यापि नाम धसु आसु नसु आसु इति भवति अनन्तरम् अस्य समुदायस्य धसु आसु नसु आसु अस्य समुदायस्यापि प्रातिपदिकसंज्ञा भविष्यति अस्य समुदायस्यापि प्रातिपदिकसंज्ञा भविष्यति अर्थवदिति नास्ति तर्हि अस्य समुदायस्यापि प्रातिपदिकसंज्ञा भविष्यति तर्हि समुदायस्य प्रातिपदिकत्वं जातं तर्हि प्रातिपदिकावयवत्वं प्रत्येकस्मिन् प्रातिपदिकावयवत्वं तत्र सर्वत्र सुप्रत्यये वर्तते खलु समुदायस्यापि प्रातिपदिकत्वं जातम् अतः प्रातिपदिकावयवत्वं तत्र प्रत्येकं वर्णेभ्यः उत्पन्ने सुप्रत्यये वर्तते तर्हि समुदाय प्रातिपदिकत्वात् तदवयवत्वात् तदवयवानां सुपां लुप् भविष्यति तर्हि किं जातं ध न इत्येव जातं सर्वेषां तत्र सुप्रत्ययानां लुप् भविष्यति यतोहि समुदायस्यापि प्रातिपदिकसंज्ञा अस्ति तदवयवत्वात् सर्वेषां सुप्रत्ययानां लुप् भविष्यति तथा च किं जातम् इदानीं ध न इत्येव जातम् पूर्वं समुदायस्य प्रातिपदिकसंज्ञा न भवति पूर्वम् अवयवानामेव प्रातिपदिकसंज्ञा भवति कुतः अन्तरङ्गत्वात् अवयवानां पूर्वम् उपस्थितिः अस्ति पूर्वोपस्थितिः अवयवानाम् इदानीं पूर्वं धकारस्य उच्चारणमस्ति अनन्तरम् अकारस्य उच्चारणम् अनन्तरं नकारस्य उच्चारणं क्रमेण वर्तते धन इत्यत्र तर्हि येन क्रमेण उच्चारणं वर्तते तत्र तेनैव क्रमेण वर्णाः बुद्धिस्थाः भवन्ति तर्हि पूर्वं धकारः बुद्धिस्थः भवति तर्हि पूर्वोपस्थितत्वात् धकारस्य पूर्वं प्रातिपदिकसंज्ञा अनन्तरम् अकारः उपस्थितः भवति तदनन्तरं नकारः तदनन्तरम् अकारः तदनन्तरं धसु आसु नसु आसु इत्यस्य समुदायस्य प्रातिपदिकसंज्ञा भविष्यति अवगतं वा समुदायसंज्ञा पूर्वं न भवति समुदायसंज्ञा अवयवानां प्रातिपदिकसंज्ञानन्तरमेव समुदायस्य प्रातिपदिकसंज्ञा भविष्यति तदेव उच्यते अत्र पूर्वोपस्थितत्वात् अस्ति पूर्वोपस्थित इदानीं धकारः पूर्वोपस्थितः अस्ति अल्पापेक्षत्वं न उपस्थिति निमित्तं केवलम् उपस्थिति कृतं पूर्वम् उपस्थितिः यस्य वर्तते तस्य अन्तरङ्गत्वं तावदेव तत्र पुनः उच्यतां पंक्तिः समुदाय संज्ञा च अंतर्गतत्वात् अव्ययव्य प्रातिपदिकत्वात् समुदाय संज्ञा च अंतरंगत्वाद् अवयवे अंतरंगत्वाद् इति हेतुः अवयवेभ्यः प्रातिपदिकत्वे अवयवानां प्रातिपदिकत्वे
पूर्वम् अवयवानां प्रातिपदिकत्वम् अन्तरङ्गत्वात् प्रातिपदिकत्वे सति स्वादिविभक्तिरां सुप्रत्ययस्य उत्पत्ति तर्हि सुपि सति समुदाय संज्ञा प्रवर्तते तदनन्तरं समुदायस्य प्रातिपदिक संज्ञा भवति धासु आसु नासु आसु इत्यस्य समुदायस्य हाँ युगपत् युगपत् कथं भवति समुदायस्य प्रातिपदिक संज्ञा यदि पूर्वं भवेत् समुदायस्य यदि पूर्वं क्रियते अवयवानाम् अनन्तरं क्रियते तर्हि तत्र सुपां प्रातिपदिकावयवत्वं न सिद्ध्यति किंच युगपत् अपि युगपत् किमर्थं यावता येन क्रमेण उपस्थितिः वर्तते तेन क्रमेण तस्य तस्य वर्णस्य प्रातिपदिक संज्ञा प्राप्ता एव अस्ति अन्तरङ्गत्वात् पूर्वं धकारस्य तर्हि तत् कुतः न भवति तदानीं यदि पूर्वं धकारः उपस्थितः सः अर्थवान् अस्ति प्रत्यय भिन्नः धातु भिन्नः प्रत्ययान्त भिन्नः अस्ति सः धकारः तर्हि तस्य पूर्वं भविष्यति अनन्तरम् अकारस्य अर्थवन्तः न सन्ति अत्र अर्थवन्तः सर्वे वर्णाः अर्थवन्तः इति नाभिप्रायः सर्वेषां वर्णानाम् अर्थवत्वं नास्ति धनघटकधकारस्य अर्थवत्वं नास्ति वनघटकधकारस्य अर्थवत्वं नास्ति अन्यथा वनम् इति प्रत्युदाहरणपरकभाष्यं विरुद्धं स्यात् अर्थवदिति किं वनम् इत्यादौ प्रतिवर्णं संज्ञा मा भूत् इति उक्तं खलु तत्र अर्थवत्वं नास्ति तस्य अर्थवन्तो वर्णाः इत्यस्य सर्वे वर्णाः अर्थवन्तः इत्यभिप्रायः एकदेशी भाष्ये सिद्धान्ते तथा नास्ति अनर्थका एव अनर्थका एव हाँ आकडाराधिकारीयत्वम् अस्याः प्रातिपदिकसंज्ञायाः नास्ति किंच अत्र किम् एका संज्ञा इति कयो युगपत् का संज्ञा कस्य तथा नास्ति एकस्यैव यदि संज्ञाद्वयं भवति चेत् तदानीम् आकडाराधिकारे यदि अस्ति तदानीं व्यापरानवकाशः इत्यादिकं भवति किन्तु अत्र तथा नास्ति अत्र समुदायः भिन्नः अस्ति समुदायः नाम कः समुदायः धासु आसु नासु आसु इति समुदायः वर्तते अस्य समुदायस्य प्रातिपदिकसंज्ञा भवति समुदाय इदानीं ध न इति समुदायस्य प्रातिपदिकसंज्ञां कृत्वा अनन्तरं तादृशसमुदायस्य प्रत्येकम् अवयवानां प्रातिपदिकसंज्ञा न तथा न भवति तथा सति सुपः लुक् न स्यात् प्रातिपदिकावयवत्वाभावात् इदानीं पूर्वं किं भवति अवयवानां भवति ध इत्यस्य पूर्वं प्रातिपदिकसंज्ञा तथा सुबुत्पत्ति अ इत्यस्य प्रातिपदिकसंज्ञा तथा सुबुत्पत्ति न इत्यस्य सु अनन्तरम् अ इत्यस्य तदनन्तरं सु एवं रीत्या ध सु अ सु न सु असु इति समुदायः जातः अस्य समुदायस्य पुनः प्रातिपदिकसंज्ञा भवति चेत् प्रातिपदिकावयवत्वं प्रत्येकं सुप्रत्यये वर्तते एवञ्च लुक् भविष्यति अवगतं वा हाँ अग्रे इति तस्य तत् अवयवत्वम् अक्षतम् इति तस्य तत् अवयवत्वम् अक्षतम् इति अवयवत्वोपपादनार्थमेव प्रत्येकं वर्णेभ्यः उत्पन्नाः ये सुप्रत्ययाः तेषां प्रत्ययानां प्रातिपदिकावयवत्वम् अवयवत्वं कथं वर्तते इति बोधयितुम् अयं ग्रन्थः प्रवृत्तः अन्तरङ्गत्वात् अवयवानां प्रातिपदिकत्वे सति सुपि सति ततः समुदायस्य प्रातिपदिकसंज्ञा भवति तदानीमेव अवयवत्वं प्रत्येकं सुप्रत्ययानां भवति अवगतम् अक्षतं नाम अवयवत्वम् अस्ति अक्षतं नाम अबाधितम् इदानीं किमस्ति धन इति वर्तते तत्र प्रत्येकं वर्णानां प्रातिपदिकसंज्ञा
भविष्यति पूर्वं भविष्यति भविष्यति तदनन्तरं प्रातिपदिकसंज्ञानन्तरं सु सोः उत्पत्तिः प्रत्येकं वर्णेभ्यः तर्हि ध सु असु न सु असु अनन्तरम् अस्य समुदायस्य तत्र प्रातिपदिकसंज्ञा पुनः भवति चेत् अस्य प्रातिपदिकस्य अवयवाः प्रत्येकं वर्णेभ्यः उत्पन्नाः सुप्रत्ययाः भवन्ति तर्हि तेषां सर्वेषामपि लुक् सुपो धातु प्रातिपदिकयोः इत्यनेन लुक् भवति तर्हि ध न इत्येव अवशिष्यते ध न इत्येव अवशिष्यते सोः श्रवणापत्तिस्तु नास्ति सोः श्रवणापत्तिः नास्ति किन्तु नलोपाद्यापत्तिः जष्ट्वापत्तिः नलोपापत्तिः जष्ट्वापत्तिः इत्यादिकं भवति धकारस्य जष्ट्वं तत् पदत्वं स्यात् तर्हि जष्ट्वं स्यात् झलां जषोन्ते नकारस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन लोपः स्यात् इत्याद्यापत्तिः तु वर्तते किन्तु सोः श्रवणापत्तिः नास्ति तत्रैव अग्रे हाँ इत्यस्मात् सुपादयः न भवन्ति यतोहि समुदायस्यैव एकत्वम् अवयवानाम् एकत्वं नास्ति इति तत्र किं समवायस्य एकत्वं नाम समुदायस्यैव एकत्वं भवति एकत्वं नाम एकत्वविवक्षायां सुपादयः भवन्ति एकत्वं न तत् एकवचनम् उत्सर्गतः करिष्यते इति इदानीं मूलग्रन्थस्य आशयः इदानीं प्रतिपाद्य वस्तुतः इदं प्रत्युदाहरणं नास्त्येव भाष्येपि वनम् इति प्रत्युदाहरणम् उक्त्वा धनमिति न उक्तं वनमित्येव उक्तं वनमिति प्रत्युदाहरणम् उक्त्वा अनन्तरं अनर्थकसमुदायस्य व्यावृत्तिरेव फलम् अन्ततो गत्वा उक्तमस्ति तच्च शब्दरत्नकारैः वक्ष्यते किन्तु मूलकारैः किम् उक्तम् अर्थमिति प्रत्येकं वर्णानां प्रातिपदिकसंज्ञा मा भूत् इत्येतदर्थम् अर्थवद्ग्रहणं सत्याञ्च प्रातिपदिकसंज्ञां हुंफटादिभ्यः इव सोः दुर्वारत्वात् इति ग्रन्थः मूले वर्तते खलु तस्य ग्रन्थस्य व्याख्यानं प्रचलति अयं सिद्धान्तः इति न मन्यताम् मूलग्रन्थस्य व्याख्यानं प्रचलति इदानीम् अग्रे स्वयं वक्ष्यते ग्रन्थकारे तत्र सोः उत्पत्तिः इति वक्तुमेव न शक्यते प्रत्येकं वर्णेभ्यः सोः उत्पत्तिः वस्तुतः न भवितुम् अर्हति तथा च इदं प्रत्युदाहरणं नैव युक्तम् तर्हि किम् अर्थवद् इत्यस्य प्रयोजनमस्ति तर्हि अग्रे दशदाडिमानि षड् अपूपाः इति समुदायः निरर्थकः यः समुदायः सार्थकपदानां निरर्थकः समुदायः यः वर्तते सः समुदायः अस्य अर्थवद् इत्यस्य व्यावर्त्यत्वेन इष्टः अस्ति पचति ध्वनित् इत्यादौ न अव्ययानां पचति ध्वनति इत्यादौ नावयवानां सा धातु प्रत्ययान्त पदयोस्तद् अव्यय प्रत्वेन तत्र तन्निषेधात् धातु प्रत्ययान्त पदयोः अथवा धातु प्रत्यय पदयोः प्रत्ययपदस्य धातुपदस्य प्रत्ययपदस्य तदवयवपरत्वेन नाम अत्र अर्थवत् अधातुः अप्रत्ययः इति सूत्रे धातुपदमस्ति प्रत्ययपदमस्ति तर्हि धातुपदं धात्ववयवपरम् धातुपदं धात्ववयवपरम् प्रत्ययपदं प्रत्ययावयवपरम् तर्हि इदानीं सूत्रस्य अर्थः कः भवति धात्ववयवभिन्नस्य प्रत्ययावयवभिन्नस्य अर्थवत् शब्दस्वरूप प्रत्ययान्तावयवभिन्नस्य अर्थवत् शब्दस्वरूपस्य प्रातिपदिकसंज्ञा स्यात् इति अर्थः भवति इदानीं पचति ध्वनति इत्यत्र अत्र समुदायस्य अत्र तु प्रत्येकं वर्णानाम् अर्थवद्ग्रहणाभावे प्रत्येकं वर्णानां प्रातिपदिकसंज्ञापत्तिः वक्तुं न शक्यते धन वन इत्यादिषु प्रत्येकं वर्णानां प्रातिपदिकसंज्ञा आपादिता अस्ति अर्थवद्ग्रहणाभावे किन्तु पचति ध्वनति इत्यादौ न आपादयितुं न शक्यते अतः पचति इत्यत्र पच् इति वर्तते धातु अनन्तरम् अति इति प्रत्ययः इति मन्यताम् तत्र पूर्व अर्थवत् सूत्रे धातुपदं धात्ववयवपरम् तर्हि धात्ववयवभिन्नस्य प्रातिपदिकसंज्ञा भवति अर्थवद्ग्रहणं नास्ति चेदपि
इदानीं पकारस्य प्रातिपदिकसंज्ञा भविष्यति वा न कुतः धातुपदं धात्ववयवपरम् धातुपदं धात्ववयवपरमस्ति तर्हि सूत्रस्य कः अर्थः भवति धात्ववयवभिन्नस्य प्रत्ययपदं प्रत्ययावयवपरम् तथैव भैरवमिश्रैः लिखितं प्रत्ययपदं प्रत्ययावयवेपि प्रत्ययत्वव्यवहारः अस्ति प्रत्ययपदं प्रत्ययावयवपरं भवति बहुत्र अस्ति व्याकरणशास्त्रे प्रत्ययपदस्य प्रत्ययावयवत्वे प्रत्ययावयवेपि प्रत्ययपदस्य व्यवहारः भवति तद् अपूर्वं किमपि नास्ति धातुपदं धात्ववयवपरं प्रत्ययपदं प्रत्ययावयवपरमस्ति तर्हि धात्ववयव भिन्नस्य प्रत्ययावयव भिन्नस्यैव प्रातिपदिकसंज्ञा क्रियते अर्थवद्ग्रहणाभावेपि पचति इत्यत्र पकारस्य धात्ववयवत्वात् अकारस्यापि धात्ववयवत्वात् चकारस्य धात्ववयवत्वात् पुनः अकारः तस्य प्रत्ययावयवत्वात् व्यपदेशिवद्भावेन ति इत्यत्र तकारः प्रत्ययावयवः इकारः प्रत्ययावयवः वर्तते तर्हि तद् भिन्नत्वं नास्ति धात्ववयव भिन्नत्वं प्रत्ययावयव भिन्नत्वम् अत्र नास्ति कुत्रापि व्युत्पन्नानां यदा व्युत्पन्नः कोऽपि शब्दः स्वीक्रियते चेत् तत्र प्रत्येकं वर्णेभ्यः तत्र प्रातिपदिकत्वापत्तिः आपादयितुं न शक्यते यतोहि धात्वपदं धात्ववयवपरं प्रत्ययपदं प्रत्ययावयवपरं भवति तथा च धात्ववयव भिन्नस्य प्रत्ययावयव भिन्नस्यैव प्रातिपदिकसंज्ञा भवति अतः अर्थवद्ग्रहणाभावे व्युत्पन्नशब्दघटकं घटकानां प्रत्येकं वर्णानां तु आपत्तिः नास्ति तर्हि कुत्र आपत्तिः वक्तव्या अव्युत्पन्नानां विषये एव तत्र अव्युत्पन्नाः ये शब्दाः तत्र प्रकृतिप्रत्यय विभागज्ञानपूर्वकशास्त्रस्य प्रवृत्तिः न भवति तर्हि तत्र प्रकृतिप्रत्यय विभागज्ञानं नास्ति इति कृत्वा तत्र धात्ववयवत्वं धकारे अस्ति अकारे अस्ति इत्यादिकं नास्ति ज्ञानम् अतः तत्र अर्थवद्ग्रहणाभावे धकारस्य अकारस्य नकारस्य एतेषां प्रातिपदिकत्वापत्तिः स्यात् अवगतम् इदानीं प्रश्नः भवति धातुपदं यदि धात्ववयवपरं तर्हि धातोः प्रातिपदिकसंज्ञायाः व्यावृत्तिः कथं स्यात् धातोः प्रातिपदिकसंज्ञायाः व्यावृत्तिः कर्तव्या खलु भू इति धातुः तस्य प्रातिपदिकत्वम् इष्टं वा नेष्टं धातुः यः वर्तते स तु न धात्ववयवः भू इत्यत्र भकारस्य तु धात्ववयवत्वमस्ति ऊकारस्य धात्ववयवत्वमस्ति तर्हि धातुपदं यदि धात्ववयवपरं तर्हि धात्ववयवभिन्नस्य प्रातिपदिकसंज्ञा भवति इति अर्थस्य तर्हि भू भकारस्य अथवा पकारस्य पच् इत्यत्र पकारस्य धात्ववयवत्वमेव अस्ति तस्य प्रातिपदिकसंज्ञा न स्यात् अकारस्य धात्ववयवत्वम् अस्ति तस्यापि प्रातिपदिकत्वं न स्यात् चकारस्य धात्ववयवत्वं किन्तु पच् इति धातोस्तु स्यात् इति शंका भवति किन्तु तथा वक्तुं न शक्यते यतोहि व्यपदेशिवद्भावेन धातोरपि धात्ववयवत्वम् अस्ति व्यपदेशिवद्भावेन पच् इति धातुरपि पच् धातोः अवयवः एव व्यपदेशिवद्भावेन स्वस्मिन् स्वघटकत्वं स्वघटितत्वम् एतत् धर्मद्वयम् आरोप्यते तर्हि पच् इति धातौ एव धातुघटकत्वम् इत्युक्ते धात्ववयवत्वं व्यपदेशिवद्भावेन वर्तते इति कृत्वा यदि धातुपदं धात्ववयवपरं तर्हि धात्ववयवस्यैव निषेधः भविष्यति प्रातिपदिके धातोः कथं निषेधः तर्हि धातोरपि व्यपदेशिवद्भावेन धात्ववयवत्वात् तत्र धात्ववयव भिन्नत्वं नास्ति इति कृत्वा धातोरपि प्रातिपदिकसंज्ञायाः व्यावृत्तिः भवति अवगतम् धातौ धात्ववयवत्वम् अस्ति न वा व्यपदेशिवद्भावेन अस्ति धातौ धात्ववयवत्वं व्यपदेशिवद्भावेन स्वस्मिन् स्वघटकत्वं स्वघटितत्वं स्वघटकत्वं स्वावयवत्वम् इति स्वावयवत्वम् आरोप्यते स्वस्मिन्नेव स्वघटकत्वं तर्हि धातौ अपि धातुघटकत्वम् अस्ति इति स्वीकृत्य
तत्र तस्यापि प्रातिपदिकसंज्ञायाः निषेधः भवति। एवञ्च कुत्रापि आपत्तिः नास्ति। व्युत्पन्नेषु शब्देषु कुत्रापि तत्र प्रातिपदिकसंज्ञायाः घटकानां प्रातिपदिकसंज्ञायाः आपत्तिः नास्ति। अव्युत्पन्ने अव्युत्पन्नानामेव तत्र प्रत्येकं वर्णानां घटकीभूतानां प्रत्येकं वर्णानां आपाद्या प्रातिपदिकसंज्ञा। हाँ, अग्रे समुदाय। हाँ, अच्छा। नाम तत्र अस्माभिः किं क्रियते, समुदाये अवयवभेदः न स्वीक्रियते, अतएव अवयवभेदः न स्वीक्रियते। एवं अतएव समासग्रहणस्य नियमार्थः एवं प्रत्ययान्तसमुदायः प्रत्ययान्तो न तत्र समुदाये अवयवभेदः स्वीक्रियते, समुदाये अवयवभेदः स्वीक्रियते। भिन्न अस्माभिः एतत् समासग्रहणस्य तत्र तु अवयवात् भिन्नः समुदायः इत्येव सः अपि अस्ति। हाँ, भवितुमर्हति। एवमेव भवितुमर्हति। आमाम् आं भवितुमर्हति, एवं भवितुमर्हति, सत्यं। धातौ इदानीं अधातु इत्यस्य धातु अवयव भिन्नम् इत्यर्थः। तर्हि धातुः यः वर्तते तत्र प्रत्येकं वर्णेषु तु अवयवत्वं भवति, किन्तु धातौ अवयवसमुदायरूपे तादृश अवयवसमुदायरूपे धातौ कथं धात्ववयवत्वं, तत्र धात्ववयवत्वं कथं, तर्हि तत्र व्यपदेशवद्भावेन इति वर्तते कश्चन संप्रदायः। अस्तु, अग्रे। तस्मात् अव्युत्पन्न प्रातिपदिकावयवेभ्यः तदुत्पत्तिः तस्मात् आपाद्या। कस्मात् तदुत्पत्तिः आपाद्या। अव्युत्पन्न प्रातिपदिकेभ्यः एव तदुत्पत्तिः आपाद्या, न तु व्युत्पन्न प्रातिपदिकेभ्यः। अव्युत्पन्न प्रातिपदिकानां अव्युत्पन्न प्रातिपदिक घटक प्रत्येकं वर्णेभ्यः घटकेभ्यः प्रत्येकं वर्णेभ्यः एव तदुत्पत्ति इत्युक्ते प्रातिपदिकत्व प्रयुक्त सोरुत्पत्ति विभक्त्युत्पत्ति आपाद्या, न तु व्युत्पन्न प्रातिपदिक घटकानां घटकेभ्यः प्रत्येकं वर्णेभ्यः तदुत्पत्ति आपाद्या। तत्र अधातु अप्रत्यय इत्यादि पर्युदासस्य प्रवृत्तेः सोः उत्पत्तिः सुप्रत्ययस्य उत्पत्तिः धनवन घटक प्रत्येकं वर्णेभ्यः धनवन घटकेभ्यः प्रत्येकं वर्णेभ्यः सोः उत्पत्तिः आपाद्यते खलु। अर्थवत् ग्रहणाभावे किं स्यात्, धन घटक प्रत्येकं धन घटकेभ्यः वन घटकेभ्यः प्रत्येकं वर्णेभ्यः सोः दुर्वारत्वात् इति उक्तं मूलकारैः। तर्हि एते सर्वे अपि अव्युत्पन्न शब्दाः धन वन तत्र प्रकृति प्रत्यय विभागः नास्ति। तर्हि अव्युत्पन्नाः ये शब्दाः तद्घटकेभ्यः प्रत्येकं वर्णेभ्यः एव अर्थवद्ग्रहणाभावे सोः उत्पत्तिः आपाद्या, प्रातिपदिकत्व प्रयुक्ता सोः उत्पत्तिः आपाद्या, न तु व्युत्पन्नाः ये शब्दाः तद्घटकेभ्यः प्रत्येकं वर्णेभ्यः। यतोहि तत्र कश्चन धातुः भवति, कश्चन प्रत्ययः भवति, तर्हि प्रत्ययावयवत्वमेव अस्ति, धात्ववयवत्वमेव अस्ति। तत्र अधातुः अप्रत्यय इत्यादि पर्युदासः भविष्यति, तत्र प्रातिपदिकसंज्ञा न भवति। हाँ,
धनशब्दस्य धिनोतेर् धनमिति व्युत्पत्तिपक्षे तु वनाद्युदाहरणं बोद्धव्यम्। बोद्धव्यम्। यदि धन शब्दस्य धिनोतेर्धनम् इति किञ्चित् व्युत्पत्तिः वर्तते स्वीक्रियते चेत् व्युत्पन्नः धनशब्दः इति उच्यते चेत् तर्हि वनादि उदाहरणं बोध्यं। भाष्ये तु वनम् इत्येव उक्तं, धनमिति नोक्तं, वनादि उदाहरणं बोध्यम्। एवञ्च वनादि शब्द यदि धनशब्दः अपि व्युत्पन्नः तत्र निरुक्तकारैः तथा व्युत्पत्ति प्रदर्शिता। निरुक्तकारे धिनोतेर्धनम् इति व्युत्पत्ति निरुक्ते प्रदर्शिता अस्ति। तर्हि धनशब्दस्य यदि व्युत्पन्नत्वं स्वीक्रियते तर्हि तद्घटकेभ्यः प्रत्येकं वर्णेभ्यः सोः उत्पत्तिः आपादयितुं न शक्यते। तर्हि वनादि उदाहरणं बोध्यं। भाष्ये तु वनम् इत्येव उदाहरणं, धनमिति नास्ति। धातुजमाः भवति चेत् तर्हि तत्रापि उत्पत्तिः नैव आपादयितुं शक्यते, सोः उत्पत्तिः आपादयितुं न शक्यते। यदि सर्वेषां तथा अस्ति कि काचित् व्युत्पत्तिः अस्ति चेत् तर्हि कश्चन धातुः अस्ति, कश्चन प्रत्ययः अस्ति चेत् तत्रापि आपादयितुं न शक्यते। अव्युत्पत्तिपक्षे एव अयं दोषः दातव्यः, अयं दोषः तस्मिन्नेव पक्षे दातव्यः। ध्वनितं चेत् अथवा कः दोषः भवेत् तर्हि अग्रे वक्ष्यते। दश दाडिमानि षड् अपूपः इति समुदायस्य प्रातिपदिकसंज्ञा आपत्तिः, प्रातिपदिकसंज्ञापत्तिः इति दोषः अग्रे उच्यते। एतत् सर्वम् अयं वस्तुतः दोषः नास्ति, एतत् सर्वं खण्डितमस्ति। अर्थवद्ग्रहणाभावे कुत्र दोषः इति स एव दोषः मुख्यः दोषः। ध्वनितं चेदं भाषिकैः कुत्रापि नास्ति। ध्वनितं चेदं भाषिकैयटयोः तस्मान्न लोपाद्य वन्द्यते। ध्वनितं चेदं भाष्ये कैयटयोः, भाष्ये कैयते च एतत् सर्वं ध्वनितम् उक्तमस्ति। ध्वनितमस्ति। किम् इदं प्रत्येकं वर्णेभ्यः सुबुत्पत्तिः इत्यादिकं ग्रहणाभावे स्यादिति नास्ति। तस्मान्न लोपाद्य तस्मात् नलो तर्हि किम् इदानीं स्यात् प्रातिपदिकसंज्ञा। इदानीं सोः श्रवणापत्तिस्तु नास्ति, श्रवणापत्तिः नास्ति, तर्हि दोषः कः इति चेत् तत्र उच्यते न लोपप्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भविष्यति, धकारस्य जस्त्वं भविष्यति। एतत् तर्हि धनम् इति तस्य स्थाने किमपि अन्यदेव भविष्यति। धकारस्य जस्त्वं दकारः, नकारस्य लोपः, तर्हि किं स्यात्? तर्हि सः दोषः न लोपापत्तिः जस्त्वापत्तिः अयं दोषः। अस्तु, किञ्चित् विरामं कुर्मः। आचार्यः किञ्चित् विरम्य अग्रे किमस्ति? इदम् अव्येभ्य एव तेभ्यो इदम् एकवचनात् पश्चात्